हरेश कुमार नामधेयस्य लावण्या नाम्ने वंशी कृतिकेश नामधेयस्य श्रीवत्सा नामधेयस्य सकुटुम्बस्य दमानस्य सकुटुम्बानां अंदरू మీ గోత్రనామ మనసులో అనుకోండి అస్మాకం అనుకోండి अस्माकं कुटुम्बानां मम क्षेमस्थैर्य धैर्य वीर्य विजयः आयुरारोग्यैश्वर्यदातं श्री महाधन्वन्तरे सूर्यधन्वन्तरे समेतः नारायण अनुग्रहफलितार्थं कल्पेन अर्चन पूजामहं करिष्ये ओम वेदाः वेदं मुनिसम्मन्तम् आदित्यवर्णं सुष्माद्वान्वान्त्रयः नमः सुप्रविदनस्य महाधन्वन्तरे रक्षानुग्रहफलिता सिंहाधनलक्ष्मी कृपाकटाक्षफलितार्थं जलेन हन्तकर्पूरमङ्गल नीराजनं समर्पयामि नीराजनेन मन्त्रपुष्पार्चनं समर्पयामि ओम शतमानं भवति शतायुर्वेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठदीर्घदीर्घायुष्मान् भव सर्वं श्रीमहा धन्वन्तरे कृपाकटाक्षफलसिद्धिरस्तु अग्निर्भवाय राजभवाय मन्ये रविमन्यमाणै पुत्रै दीर्घायुष्मान् भव अग्ने तवदानुग्रहफलदानस्महाधन्वन्तरे रक्षासिद्धिरस्तु सूर्यनारायण कृपाकटाक्ष फलसिद्धिरस्तु अकालनिहन्त्रनिवारणं श्री महासूर्यनारायण अनुग्रहफलसिद्धिरस्तु श्रीशैलेशदहापात्रं देवक्यादिगुणारुणं यतीन्द्रं प्रवरं मुन्दे रम्यध्यामाकरं मुनिम्